भवद्भ्यः सर्वेभ्यः अत्र नमो वाक् पुरस्सरं धन्यवादान् समर्प्य विरमामि। आचार्येभ्यः कुम्बेन्द्र विनायककुमारवर्येभ्यः धन्यवादाः। बहवः विषयाः सन्ति तत्र अस्माकं किमस्ति श्रोतॄणामपि अभावः अस्ति अतः इदं शीघ्रं समाप्य तत्र गन्तव्यं we have heard that there is no audience so we have to complete our session as early as possible. ಆನಿದ್ಯಾ ಮಾಡಬೇಕು ಆನಿದ್ಯಾ शारदा शारदा भोज वदना वदना भोज सर्वदा सर्वदा सन्निधिं क्रिया नमस्ते भाई सभापतिश्च नमो नमः। भारतीय दूत शास्त्र समुद्रश केन्द्रे अहं प्रथमवारं संगोष्ठ्यां भागं गृह्णन् अस्मि। मम विषयः वर्तते महाभारते सनातनधर्मः। महाभारते सनातनधर्मविषये बहवः विषयाः सन्ति वयं सर्वे जानीमः। तत्र कश्चन ऋषिः माण्डव्यः इति तस्य नाम। सः महान्तं तपश्चकार। यत्र सः तपः कृतवान् तस्मिन् राज्ये राजभवने चौर्यकार्यं सञ्जातं। चौर्यकार्यं केन कृतम् इति अन्वेषणाय राजा बहून् मन्त्रिणः प्रेषयामास। मन्त्रिणः सेवकान् प्रेषितवन्तः। एवम् अटन्तः महान्तम् एकं महत् वनं प्रविष्टवन्तः। तत्र अयं माण्डव्यः तपः कुर्वन् आसीत्। तत्रैव वने चौराः अपि प्रविष्टवन्तः। तस्मिन् समये चौराः बहु चतुराः भवन्ति। राजभटाः अयमेव चोरः इति कृत्वा माण्डव्यं राज्ञः निकटे नीतवन्तः। एवं यावत्पर्यन्तं राज्ञः निकटे अयं नीतः तावत्पर्यन्तम् अयं ध्यानासक्तः, ध्याने एव मग्नः आसीत्। किमपि पृच्छति राजा मन्त्रिणः, अयं किमपि न वदति। तदानीं समाधिस्थितेः उत्थितवान्, अहं कुत्र अस्मि, किमर्थम् एते माम् आहूतवन्तः इत्यादि विषयान् सः तदनन्तरं ज्ञातवान्। राज्ञी वदति, अहं चौर्यकार्यं न कृतवान्, वृथा भवतां सेवकाः माम् आहूतवन्तः अत्र इति। एवं वदन् अहं यावत् मम बुद्धिः आगता ततः प्रभृति प्रायः अहं ज्ञात्वा दोषमेव नाचरितवान्। तथापि मम ईदृश्याः परिस्थितेः कारणं किम् इति कारणम् अन्विष्य साक्षात् यमलोकमेव जगामि। साक्षात् तत्र गत्वा यमधर्मराजं पृच्छति। अहं ततः प्राक् तत्र राजा एव एनं शूल्बे स्थापयितुम् आदिष्टवान्। यदा शूल्बे अयं स्थापयितुम् अन्यैः उद्युक्तः तस्मिन्नेव समये एव तस्य शिष्यः आगत्य अनेन किमपि नापराधं कृपया एनं त्यजतु इति प्रार्थितवन्तः। अस्य सर्वस्यापि कारणम् अन्विष्य यमालयं सः गत्वा यमराजं पृच्छति, किमर्थमहं शूल्बे स्थापितः राज्ञा इति। तदानीं यमधर्मराजः कथयति, भवद्भिः पापमेव नाचरितम् इति उक्तं, तथापि बाल्ये भवता कश्चन किञ्चित् लघुपापकार्यम् आचरितं वर्तते। तर्हि किं तत् मया मम स्मरणे तु नास्ति इति पृच्छति। तदानीं यमराजः कथयति, अस्माकं प्रान्ते बिम्बि इति उच्यते मातृभाषायां। बाल्ये तत् प्राणिविशेषं गृहीत्वा तस्य यत् पुच्छविशेषः वर्तते तत्र भवान् रज्जुं संस्थाप्य तद् उपरि गच्छति यदा तदानीं तद् अधः आनयति स्म।
पुनः तदुपरि गच्छति तद् अधः आनयति स्म। एतादृश क्रीडा भवद्भिः कृता आसीत्। तत् कारणात् इदानीं भवान् शुल्बे आरोपितः राज्ञा इति कथयति। तदानीम् एतत् सर्वं मया कृतम् इति तत् बाल्ये यत् अपराधं मया आचरितं तत्तु भवद्भिः भवता परिगणनं न कर्तव्यम्। अतः मया किमपि आचरणं न कृतं, भवद्भिः दोषः कृतः इति अयं कथयति। एवं कथयन् तस्मै शापमपि ददाति। इतः परं भवान् निकृष्टयोः जन्म प्राप्नोति। अतः एव महाभारते सः दासीपुत्रत्वेन विदुरत्वेन जन्म प्राप यमधर्मराजः। एवमेव माण्डव्यः ततः प्रवृत्ति एवं लोके नियमं करोति। 14 वर्षपर्यन्तं यो यः दोषं करोति तत् दोषत्वेन न परिगण्यते। अत एव अद्यापि अयमेव नियमः अस्माकं भारतसर्वकारेऽपि प्रायः सर्वत्र देशे अयं नियमः वर्तते। 14 वर्षपर्यन्तं यः कोऽपि किमपि अनुचितं कार्यं करोति चेत् तत् बालापराधत्वेन परिगण्यते। तस्मै तु विशेषशिक्षा नैव दीयते इति एकः विषयः। द्वितीयः विषयः, महाभारते युद्धं सञ्जातं, बहवः न सर्वे योद्धारः मृताः। धृतराष्ट्रः पृच्छति युधिष्ठिरं, ये मरणं प्राप्तवन्तः तेषां संख्यां वदतु इति। एकेन श्लोकेन ये रथिकाः, ये पदातयः, ये गाजिकाः, ये आश्वकाः मृताः एव कियन्तः महारथाः अतिरथाः मृताः, एतत् सर्वम् एकेनैव श्लोकेन सः कथयति। धृतराष्ट्रः पृच्छति, एतत् सर्वं कथं भवानपि योद्धा, कथम् इदानीं भवान् एतत् सम्यक् संख्यया वदति इति पृष्टे सति युधिष्ठिरः कथयति, यदा भवत्पुत्रैः वनवासार्थं वयं प्रेषिताः तदानीं लोमशाख्याः ऋषयः तत्र लब्धाः, तेषां शुश्रूषा मया कृता। तया शुश्रूषया अनुस्मृतिः इति काचित् विद्या मया अधिगता वर्तते। तस्याः विद्यायाः इदं वैशिष्ट्यं, यदि अहं ध्यानासक्तः भवामि, युद्धे कियन्तः मृताः, किं किं जातं सर्वम् अहम् अत्रैव स्थित्वा वक्तुं शक्नोमि। अतः तया विद्यया इदानीं सा संख्या भवतां पश्चात् उपस्थापिता इति कथयति। एवमेव ब्रह्मास्त्रम् इति किञ्चित् अस्त्रं वर्तते। ब्रह्मास्त्रस्य वैशिष्ट्यं किम् इति चेत् तत्र पाण्डवानां मरणाय अश्वत्थाम्ना इदं ब्रह्मास्त्रं प्रेष्यते, सर्वेषां मरणं करोतु। तदानीं कृष्णः कथयति ब्रह्मास्त्रस्य वैशिष्ट्यं किमिति। तत् अस्त्रम् अस्माकं निकटे अस्मान् मारणाय यदि आगच्छति तर्हि यदि तदुपरि वयमपि अस्माकं बलं यदि प्रदर्शयामः तत् इतोपि वर्धते। अतः भवद्भिः तूष्णीं भाव्यं, तदानीं ब्रह्मास्त्रं स्वयमेव शान्तस्वरूपं प्राप्नोति इति कथयति। कृष्णस्य इदं वचनम् अनङ्गीकृत्य भीमः किमपि कर्तुं न प्रभवति तदस्त्रम् इति कृत्वा अश्वत्थाम्नः उपरि एवं तत् ब्रह्मास्त्रस्य नाशाय बहु बलेन उद्युक्तः भवति। तदानीं तदस्त्रं भीमसेनमेव
घातयितुम् उद्युक्तं भवति। तस्मिन् समये श्रीकृष्णः पुनः कथयति, मया पूर्वं यद् वचनम् उक्तं तत् स्मृत्वा इदानीं यदि भवान् शान्ततां प्रदर्शयति तर्हि स्वयमेव तदस्त्रं नष्टं भविष्यति, तथा करोतु इति। एतादृश अस्त्राणां विषये एकैकस्यापि अस्त्रस्य वैशिष्ट्यं तत्र वर्णितं वर्तते। इदानीं तु प्रायः एतादृश अस्त्राणां प्रायः ज्ञानम् अस्माकं महाभारते वा पुराणादिषु एव लभ्यते, अन्यत्र कुत्रापि वयं प्राप्तुं न शक्नुमः इति। एवम् अस्माकं सनातनधर्माः एते सर्वे मया तत्र किञ्चित् एतत् साहित्य अकादमी संगोष्ठ्यां पत्रप्रस्तुतिः कर्तव्या इति कृत्वा अनेन व्याजेन किञ्चित् परिशीलितं, तत् अहम् अत्र उक्तवान्। अवसरं प्रदत्तभ्यः वेदान्तविभाग सहायकाचार्येभ्यः डॉक्टर श्रीकरवर्येभ्यः धन्यवादाः। अहं पुनरेकवारं अध्यक्षवर्यान् जोयस् आचार्यान् रामचन्द्र जोयस्वर्यान् एवं मम मित्राणि पंकल्यवर्याः, विश्वनाथ हेगडे महोदयाः, आदर्शवर्याः, गोविन्दवर्याः, श्रीकरवर्याः, आङ्ग्लवर्याः, एतान् सर्वान् पुनरेकवारं